प्रदोषस्तोत्राष्टकम्। सत्यं ब्रवीमि परलोकहितं ब्रवीम सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि। संसारमुल्बणं सारमवाप्यजन्तो सारोऽयमेश्वरपदाम्बुरुहस्य सेवा। ये नार्ययन्ति गिरिशं समये प्रदोषे ये नाचितं शिवमपि प्रणमन्ति चान्ये। एतत् कथाश्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरादरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसा घृसरोजपूजां। नित्यं प्रविद्धि धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तवैहैक्वलोके। कैलासशैव भुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे। नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमयेऽनुभजन्ति सर्वे। वाग्देवी घृतवल्लकी सत्मखो वेणुं ददस्पद्मजास्तां लोकेन्द्रीकरो रमा भगवती गेयप्रयोगान्विता। विष्णुसान्द्रमृदण्डवादनपयोर्देवाः समस्ता स्थिता सेवन्ते तमनुप्रदोषसमये देवं मृणानिपातम्। गन्धर्वयक्षपतगोरगसिद्धसाध्वा विद्याधरां रवराप्सरसाङ्गणश्च येन्ये त्रिलोकनिकलयः सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः। तस्मिन् महेशे विधिने यमाने सर्वे प्रसीदन्ति सुराधिनाथः। एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः प्रतिग्रहर्वयो निन्ये न दानाद्यः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणं यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीम सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि। संसारमुल्बणं सारमवाप्यजन्तो सारोऽयमेश्वरपदाम्बुरुहस्य सेवा। ये नार्ययन्ति गिरिशं समये प्रदोषे ये नाचितं शिवमपि प्रणमन्ति चान्ये। एतत् कथाश्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरादरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसा घृसरोजपूजां। नित्यं प्रविद्धि धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तवैहैक्वलोके। कैलासशैव भुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे। नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमयेऽनुभजन्ति सर्वे। वाग्देवी घृतवल्लकी सत्मखो वेणुं ददस्पद्मजास्तां। लोकेन्द्रीकरो रमा भगवती गेयप्रयोगान्विता। विष्णुसान्द्रमृदण्डवादनपयोर्देवाः समस्ता स्थिता। सेवन्ते तमनुप्रदोषसमये देवं मृणानिपातम्। गन्धर्वयक्षपतगोरगसिद्धसाध्व विद्याधरां रवराप्सरसाङ्गणश्च येन्ये त्रिलोकनिकलयः सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः। तस्मिन् महेशे विधिने जमाने सर्वे प्रसीदन्ति सुराधिनाथः। एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः प्रतिग्रहर्वयो निन्ये न दानाद्यः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणं यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीम सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्यजन्तो सारोऽयमेश्वरपदाम्बुरुहस्य सेवा। ये नार्ययन्ति गिरिशं समये प्रदोषे ये नाचितं शिवमपि प्रणमन्ति चान्ये। एतत्कथाश्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसा घृसरोजपूजां। नित्यं प्रविधि धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तवैहैक्वलोके। कैलासशैव भुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे। नित्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमयेऽनुभजन्ति सर्वे। वाग्देवी घृतवल्लकी सत्मखो वेणुं ददस्पद्मजास्तां लोकेन्द्रीकरो रमा भगवती गेयप्रयोगान्विता। विष्णुसान्द्रमृदण्डवादनपयोर्देवाः समस्ता स्थिता। सेवन्ते तमनुप्रदोषसमये देवं मृणानिपातम्। गन्धर्वयक्षपतगोरगसिद्धसाध्व विद्याधरां रवराप्सरसाङ्गणश्च येन्ये त्रिलोकनिकलयः सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः। तस्मिन् महेशे विधिने जमाने सर्वे प्रसीदन्ति सुराधिनाथः। एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः प्रतिग्रहर्वयो निन्ये न दानाद्यः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणं यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीम सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्यजन्तो सारोऽयमेश्वरपदाम्बुरुहस्य सेवा। ये नार्ययन्ति गिरिशं समये प्रदोषे, ये नाचितं शिवमपि प्रणमन्ति चान्ये। एतत् कथाश्रुतिपुटैर्न पिबन्ति मूढास्ते, जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसा घृसरोजपूजां। नित्यं प्रविधिधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तवैहैक्वलोके। कैलासशैव भुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे। नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमयेऽनुभजन्ति सर्वे। वाग्देवी घृतवल्लकी सत्मखो वेणुं ददस्पद्मजास्तां लोकेन्द्रीकरो रमा भगवती गेयप्रयोगान्विता। विष्णुसान्द्रमृदण्डवादनपयोर्देवाः समस्ता स्थिता, सेवन्ते तमनुप्रदोषसमये देवं मृणानिपातम्। गन्धर्वयक्षपतगोरगसिद्धसाध्वा विद्याधरां रवराप्सरसाङ्गणश्च येन्ये त्रिलोकनिकलयः सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः। तस्मिन् महेशे विधिने यमाने सर्वे प्रसीदन्ति सुराधिनाथः। एष ते तनयः पूर्वा जन्मनि ब्रह्मणोत्तमः प्रतिग्रहर्वयो निन्ये न दानाद्यः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी। तद्दोषपरिहारार्थं शरणं यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीम, सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्यजन्तो सारोऽयमेश्वरपदाम्बुरुहस्य सेवा। ये नार्ययन्ति गिरिशं समये प्रदोषे, ये नाचितं शिवमपि प्रणमन्ति चान्ये। एतत् कथाश्रुतिपुटैर्न पिबन्ति मूढास्ते, जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसा घृसरोजपूजां। नित्यं प्रविधिधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तवैहैक्वलोके। कैलासशैव भुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे। नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमयेऽनुभजन्ति सर्वे। वाग्देवी घृतवल्लकी सत्मखो वेणुं ददस्पद्मजास्तां लोकेन्द्रीकरो रमा भगवती गेयप्रयोगान्विता। विष्णुसान्द्रमृदण्डवादनपयोर्देवाः समस्ता स्थिता, सेवन्ते तमनुप्रदोषसमये। देवं मृणानिपातम्। गन्धर्वयक्षपतगोरगसिद्धसाध्वा विद्याधरां रवराप्सरसाङ्गणश्च येन्ये त्रिलोकनिकलयः सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः। तस्मिन् महेशे विधिने जमाने सर्वे प्रसीदन्ति सुराधिनाथः। एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः प्रतिग्रहर्वयो निन्ये न दानाद्यः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणं यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीम सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्यजन्तो सारोऽयमेश्वरपदाम्बुरुहस्य सेवा। ये नार्ययन्ति गिरिशं समये प्रदोषे ये नाचितं शिवमपि प्रणमन्ति चान्ये। एतत्कथाश्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसा घृसरोजपूजां। नित्यं प्रविधि धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तवैहैक्वलोके। कैलासशैव भुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे। नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमयेऽनुभजन्ति सर्वे। वाग्देवी घृतवल्लकी सत्मखो वेणुं ददस्पद्मजास्तां लोकेन्द्रीकरो रमा भगवती गेयप्रयोगान्विता। विष्णुसान्द्रमृदण्डवादनपयोर्देवाः समस्तास्थिता सेवन्ते तमनुप्रदोषसमये देवं मृणानिपातम्। गन्धर्वयक्षपतगोरगसिद्धसाध्वा विद्याधरां रवराप्सरसाङ्गणश्च येन्ये त्रिलोकनिकलयः सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः। तस्मिन् महेशे विधिने जमाने सर्वे प्रसीदन्ति सुराधिनाथः। एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः प्रतिग्रहर्वयो निन्ये न दानाद्यः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणं यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीम सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्यजन्तो सारोऽयमेश्वरपदाम्बुरुहस्य सेवा। ये नार्ययन्ति गिरिशं समये प्रदोषे ये नाचितं शिवमपि प्रणमन्ति चान्ये। एतत्कथाश्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसा घृसरोजपूजां नित्यं प्रविधिधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तवैहैक्वलोके। कैलासशैव भुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमयेऽनुभजन्ति सर्वे। वाग्देवी घृतवल्लकी सत्मखो वेणुं ददस्पद्मजास्तां लोकेन्द्रीकरो रमा भगवती गेयप्रयोगान्विता। विष्णुसान्द्रमृदण्डवादनपयोर्देवाः समस्ता स्थिता सेवन्ते तमनुप्रदोषसमये देवं मृणानिपातम्। गन्धर्वयक्षपतगोरगसिद्धसाध्वा विद्याधरां रवराप्सरसाङ्गणश्च येन्ये त्रिलोकनिकलयः सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः। तस्मिन् महेशे विधिने यमाने सर्वे प्रसीदन्ति सुराधिनाथः। एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः प्रतिग्रहर्वयो निन्ये न दानाद्यः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणं यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीम सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्यजन्तो सारोऽयमेश्वरपदाम्बुरुहस्य सेवा। ये नार्ययन्ति गिरिशं समये प्रदोषे ये नाचितं शिवमपि प्रणमन्ति चान्ये। एतत्कथाश्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसा घृसरोजपूजां नित्यं प्रविधिधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तवैहैक्वलोके। कैलासशैव भुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमयेऽनुभजन्ति सर्वे। वाग्देवी घृतवल्लकी सत्मखो वेणुं ददस्पद्मजास्तां लोकेन्द्रीकरो रमा भगवती गेयप्रयोगान्विता। विष्णुसान्द्रमृदण्डवादनपयोर्देवाः समस्ता स्थिता सेवन्ते तमनुप्रदोषसमये देवं मृणानिपातम्। गन्धर्वयक्षपतगोरगसिद्धसाध्वा विद्याधरां रवराप्सरसाङ्गणश्च येन्ये त्रिलोकनिकलयः सह भूतवर्गाः। प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः। तस्मिन् महेशे विधिने यमाने सर्वे प्रसीदन्ति सुराधिनाथः। एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः। प्रतिग्रहर्वयो निन्ये न दानाद्यः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी। तद्दोषपरिहारार्थं शरणं यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीम सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्यजन्तो सारोऽयमेश्वरपदाम्बुरुहस्य सेवा। ये नार्ययन्ति गिरिशं समये प्रदोषे ये नाचितं शिवमपि प्रणमन्ति चान्ये। एतत्कथाश्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसा घृसरोजपूजां। नित्यं प्रविद्धि धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तवैहैक्वलोके। कैलासशैव भुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे। नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमयेऽनुभजन्ति सर्वे। वाग्देवी घृतवल्लकी सत्मखो वेणुं ददस्पद्मजास्तां लोकेन्द्रीकरो रमा भगवती गेयप्रयोगान्विता। विष्णुसान्द्रमृदण्डवादनपयोर्देवाः समंस्तास्थिता सेवन्ते तमनुप्रदोषसमये देवं मृणानिपातम्। गन्धर्वयक्षपतगोरगसिद्धसाध्वा विद्याधरां रवराप्सरसाङ्गणश्च येन्ये त्रिलोकनिकलयः सह भूतवर्गाः। प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः। तस्मिन् महेशे विधिने यमाने सर्वे प्रसीदन्ति सुराधिनाथः। एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः। प्रतिग्रहर्वयो निन्ये न दानाद्यः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी। तद्दोषपरिहारार्थं शरणं यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीम सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्यजन्तो सारोऽयमेश्वरपदाम्बुरुहस्य सेवा। ये नार्ययन्ति गिरिशं समये प्रदोषे ये नाचितं शिवमपि प्रणमन्ति चान्ये। एतत्कथाश्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य। कुर्वन्त्यनन्यमनसा घृसरोजपूजां। नित्यं प्रविधि धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तवैहैक्वलोके। कैलासशैव भुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे। नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमयेऽनुभजन्ति सर्वे। वाग्देवी घृतवल्लकी सत्मखो वेणुं ददस्पद्मजास्तां लोकेन्द्रीकरो रमा भगवती गेयप्रयोगान्विता। विष्णुसान्द्रमृदण्डवादनपयोर्देवाः समस्ता स्थिता सेवन्ते तमनुप्रदोषसमये देवं मृणानिपातम्। गन्धर्वयक्षपतगोरगसिद्धसाध्वा विद्याधरां रवराप्सरसाङ्गणश्च येन्ये त्रिलोकनिकलयः सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः। तस्मिन् महेशे विधिने यमाने सर्वे प्रसीदन्ति सुराधिनाथः। एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः प्रतिग्रहर्वयो निन्ये न दानाद्यः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणं यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीम सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्यजन्तो सारोऽयमेश्वरपदाम्बुरुहस्य सेवा। ये नार्ययन्ति गिरिशं समये प्रदोषे ये नाचितं शिवमपि प्रणमन्ति चान्ये। एतत्कथाश्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसा घृसरोजपूजां। नित्यं प्रविधि धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तवैहैक्वलोके। कैलासशैव भुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे। नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमयेऽनुभजन्ति सर्वे। वाग्देवी घृतवल्लकी सत्मखो वेणुं ददस्पद्मजास्तां लोकेन्द्रीकरो रमा भगवती गेयप्रयोगान्विता। विष्णुसान्द्रमृदण्डवादनपयोर्देवाः समस्ता स्थिता सेवन्ते तमनुप्रदोषसमये देवं मृणानिपातम्। गन्धर्वयक्षपतगोरगसिद्धसाध्वा विद्याधरां रवराप्सरसाङ्गणश्च येन्ये त्रिलोकनिकलयः सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः। तस्मिन् महेशे विधिने यमाने सर्वे प्रसीदन्ति सुराधिनाथः। एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः प्रतिग्रहर्वयो निन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोषपरिहारार्थं शरणं यातु शङ्करम्। इति श्रीस्कन्दपुराणान्तर्गत प्रदोषस्तोत्राष्टक सम्पूर्णम्।